ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः। भवत्तिदृक्षून् भवनं विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवताश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान्। ततेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरं सार्पितचारुबाहुः आनन्दयन्तान् अभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथौ अथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगादीः। त्वदीयभृत्यौ अथ काश्यपात्तौ सुरारिवीरौ उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ। हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धां निजवासनान्धौ। तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वात् विनदन् गदावान्। ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयन् त्वां। भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।